एतावत्पर्यन्तम् अदृश्यतां गतः अस्माभिः सर्वदा इदमेव सूत्रं पठितम् अस्माभिः तस्य लोपः तस्य अदर्शनं लोपसंज्ञः स्यात् इति कस्य अदर्शनं वज्रेणुदासस्य अदर्शनं लोपसंज्ञः स्यात् इति अभवत् वज्रेणुदासः सम्यक् अस्ति वा सर्वं सः रष्या मध्ये तिष्ठति वा Что? Я что-то не Вы в понимаю. России, все у вас хорошо? Да. Yes. I'm in Russia. I'm traveling with Bhaktivedanta Goswami Maharaj. ओके इदानीं भक्तिविज्ञानस्वामी कुत्र वर्तते रष्या मध्ये वा Russia मध्ये. रष्या मध्ये समीचीनं हरये नमः नत्वा सरस्वतीं देवीं शुद्धां पुण्यां करोम्यहं पाणिनीय प्रवेशाय लघुसिद्धान्तकौमुदीं कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। तमालः नागतः किञ्चित् वदतु पद्मावती Кинчит. अयुना Давай, рассказывай. समीचीनम् Аюна? Айон Зорка, он Аучхеварта, Ван Йоганам, Джабан, Гададаш, Джабададаш, Капа Чертал, Капайся Сархал, и Тими Хешурани Сатраняна, Джасам Джамсани, Шамантиитаха, Карадиша, Караха, Учараха, Алмадьету и Самлянкаха, Халантяму, Падашантям, Халатсяту, Падаша, Хаджичаранам, Сатеш, Адештам Падам, Странtaратанортем, Саватра, Адаршанам Лопаха, Просактася, Адаршанам Лопасам, Жемсят, Тася Лопаха, Тася Итаха Лопахсет, Надех, Анадертах, Адирантина Сахита, Антината Сахитаха, Адермачаганам, Свася Часам Жемсят, Ятха Ан Ити Аю, Эшам Варнанам, Самжня Эвам Ачхал Ал Ити Адеха, Укалаха. Все. Укалаха. Ачхраса Диргапутаха, Устилаха, Вамкала Юакалуя, Сесаха Ачкрамат, Храсвадирга. Хорошо Диргапутах Самжняхсят, Саха Протекам, Удатта. Дипхедана Тритха, Учайру Датаха, Ничайра Датаха, Самахарах Сваритаха, Сахана Юдхопи Протекам, Ананашкатва Бьям Тридаха, Муханашика Вачану Ананашкаха, Муха Сахита Насикая, Учайра Ману Варнаха, Ананашика Самжняхсят, Тадитхам. Тадитхам, А Иури Эшам Варнанам, Протекам Аштадшабхидат, Хедаха. Ури Варнася Двадаша, Тасидир. Тасидирга Абхават, Эчамапи Двадаша, Эшам Храсва Абхават, Тульястя Проятным Саварнам, Таладистаном, Абьянтарак Прахеща. Ну все. पद्मावती तत् रेकार्ड् कृत्वा मां प्रति प्रेषयतु Окей. एवं क्रमेण एव तव समीपे एव तस्य उपवेशः अस्तु अंके उपविश्य यावत् वक्तुं शक्यते तावत् सर्वम् एकदा इति न पुनः पुनः किञ्चित् दूरं प्रति आगत्य ओके यतः तस्य दर्शनेन अन्येषां पठने आसक्तिः वर्धते अतः यदि तमालः बालः तस्यैव यदि आगच्छति तर्हि अस्माकं कुतो न आगच्छति इति प्रश्नः उदेति अतः अन्येषां प्रोत्साहः भवति इदानीम् अद्य स्तोश्चुनाश्चुः इति अभूत् सकारतवर्गयोः शकारचवर्गाभ्यां योगे शकारचवर्गौ स्तः इति लिखितम्
Acharya, maybe you can read all prakaranam. Yes. यावत् नैव इदानीं तमालः रष्या भाषां पठितुं शक्नोति वा? Am. ओहो, समीचीनतया पठति वा? Am. Shaknoti. इदानीम् एतत् सर्वं सूत्राणि सर्वाणि रष्यन् भाषायाम् अस्ति वा? Idanim nasti, but I will make it for him. नैव इंटरनेट मध्ये नास्ति वा? रष्यन् भाषायाम्? English bhashayam. नैव रष्यन् भाषायां नास्ति. ओहो, भवती एव लिखित्वा स्थापयतु. Okay. तथा करोतु, अन्येषाम् उपयोगः भवति. इदानीं हरिसु शेते इति वर्तते. कथं भवति इति वदतु भवती. व्रजरेणुदासस्य उपयोगः भवति, वदतु. रष्यन् भाषायामेव वदतु. हरिस् शेते, हरिः शेते. न श्रूयते. शीघ्रं वदतु. व्रजरेणुदासः वदति वा? वदतु. किं हरिः शेते. which sutra is that, Acharya? हल् सन्धि प्रकरणं. हल् सन्धि प्रकरणं. हल् सन्धि प्रकरणम् अथवा व्यञ्जन सन्धि प्रकरणम्. Stoho chuna, this sandhi? Yes, correct. इदानीं पद्मावती वदतु शीघ्रं. शृणोतु व्रजरेणुदासः. श्रवणं करणीयं त्वया. इदानीं शीघ्रं वदतु पद्मावती, समयः व्यर्थो भवति. अन्ना वदतु. अन्ना. हरिः शेते विसर्गस्य स्थने सकारस्य आदेशः भवति. तदनन्तरं स्तोश्चुनाश्चुः. तत् अनन्तरं कथं वक्तव्यं? हरिः शेते इति वर्तते. विसर्जनीयस्य सः इति सूत्रेण विसर्गस्य सः सकारः आगच्छति. अनन्तरं हरिस् शेते इति रूपम् अभूत्. अनन्तरम् इदानीं हरिस् इत्यत्र सकारः वर्तते. तस्य परे पुनः शकारः वर्तते. एवञ्च स्तोश्चुनाश्चुः इति सूत्रे किमुक्तं? सकारतवर्गयोः शकारचवर्गाभ्यां योगे शकारचवर्गौ स्तः इति उक्तम्. अतः अत्र सकारस्य शेते इति शकारः परे वर्तते. अतः सकारस्यापि अनेनैव सूत्रेण शकारः आगच्छति. एवञ्च हरिष्येते इति रूपं सिद्ध्यति इति स्फुटतया अनुवादः करणीयः. समीचीनं. भवती जानाति. इदानीम् अनन्तरम् अन्यद् वदतु. शार्ङ्गिञ्जय इत्यत्र पद्मावती वदति इदानीं. В общем, здесь это сутра. После «са», если на конце слова стоит «с» или «та варга», то перед «ша» и «ча варгой» она становится такой же буквой, в общем. И здесь примеры даются. Вот «рамащете», «рамаха», здесь висарга «ага» превращается в «с», и получается вот «стохо шчуна шчуху». То есть по этой сутре «с» заменяется на «ш». Получается «рамащете» или «рамащиноти». Вот тут. То же самое. Анна, иданим शार्ङ्गिञ्जय इत्यत्र किं वदतु? तत्र शार्ङ्गिन् नकारः अन्ते किं वर्तते इति मम प्रश्नः. अन्ते शार्ङ्गिन् इति नकारः वर्तते. समीचीनम्. अतः
तदनन्तरं जयः प्रथमः वर्णः ज तत्र च वर्गस्य तृतीयसदस्ये ज-कारः अस्ति। तेन सूत्रेण स्तोश्चुनश्चुः नकारस्य नकारः अन्तिमः वर्णः तस्य चकारस्य आदेशः भवति। नैव चवर्गः आदेशः चवर्गस्य आदेशः भवति। चवर्गे नकारस्य सावर्ण्यं ञकारेण साकं वर्तते। अतः इदानीं सूत्रे तावदेव उक्तं नकारस्य ञकारः भवति इति न उक्तं। सूत्रे किम् उक्तं तवर्गस्य पुनः चवर्गः आगच्छति तावदेव उक्तं। तवर्गे किं किं वर्तते तथ दथ न तथ द द न इति वर्तते। तस्य चवर्गः नाम किं च छ ज ज ञ एवम् आगच्छति। तत् सावर्ण्यं वर्तते अतः नकारस्य ञकारः आगच्छति। शार्ङिञ्जयः इति रूपं सिद्ध्यति। समीचीनम्। अनन्तरं किं सूत्रं वर्तते ष्टुत्वसन्धिः ष्टुनाष्टुः तद्वा षट् अस्ति शात् इति वर्तते वा क्वचित् पुस्तके वर्तते क्वचित् नास्ति। षट् परस्य तवर्गस्य चित्वं न स्यात् इति उक्तं। समीचीनम्। विष्णः प्रश्नः यस् शात् इति अन्यत् सूत्रं वर्तते। शात् नाम शात् परस्य तवर्गस्य चित्वं न स्यात् इति उक्तम्। ओके शकारात् परस्य तवर्गस्य शकारः वर्तते। कुत्र वर्तते इदानीं विष्णः इति वर्तते प्रश्नः इति वर्तते। तत्र विष्णः प्रश्नः इत्यत्र विषु नः इति विषु प्लस नः विष्णः इत्येव भवति। प्रशु नः प्रश्नः इत्येव भवति। तत्र विषु इति शकारः वर्तते पुनः तत्परे नकारः वर्तते। एवञ्चेत् शात्परस्य तवर्गस्य चुत्वं न भवति। चुत्वं यदि आगच्छति तर्हि विष्ण्यः इति भवेत्। यथा शार्ङिञ्जयः इति भवति किल तद्वदेव। एतत् सूत्रं कुतः आगतम् इदानीं वदतु। इदानीम् अस्माभिः सूत्रे किमुक्तं पश्यतु। सकारतवर्गयोः शकारचवर्गाभ्यां योगे इति लिखितम् एवं किल। एवञ्चेत् इदानीं विष्णः इत्यत्र किम् आरम्भे सकारः वर्तते वा नास्ति। विषु इति शकारः वर्तते। एवं तवर्गः वर्तते वा नास्ति। एवञ्चेत् अत्र निषेधः कुतः। यदि आगमनमेव नास्ति तर्हि निषेधः किमर्थम्। पद्मावती ज्ञातं किल। I don't know. Hey, I know you know it very well. No, I understand, but I don't know why it is nisheda. पुनः प्रश्नं वदतु भवती। प्रश्नं वदतु। विष्णः इत्यत्र विषु प्लस नः इति वर्तते। सूत्रे किमुक्तं सकारतवर्गयोः इति उक्तं। विषु इत्यत्र सकारः वर्तते वा न वर्तते। न वर्तते। तवर्गः वर्तते वा तवर्गः परे वर्तते नः परे वर्तते। अत्र वर्तते वा नास्ति। अत्र सकारतवर्गयोः इति लिखितं किल अतः वर्तते वा नास्ति। एवञ्च सकारोऽपि नास्ति तवर्गोऽपि नास्ति परे वर्तते। तद् भवतु नाम अत्र सर्वम् आपोजिट् अभूत्। इदानीं विरुद्धरूपेण वर्तते एवं किल। अत्र शार्ङिञ्जयः इत्यत्र कथम् आसीत् नकारः प्रथमम् आसीत् जयः इति परे चवर्गः आसीत्। इदानीम् अत्र किम् अस्ति। इदानीं शकारः आरम्भे वर्तते
नकारः अन्ते वर्तते। एवं चेत् अनेन सूत्रेण अत्र कार्यमेव न भवति। नकारस्य न्यकार आगमः आगमस्य अवकाशः एव यदि नास्ति तर्हि कुतो वा शात् इति सूत्रस्य आगमनं निषेधः कुतः क्रियते इति प्रश्नस्य अन्ना उत्तरं वदति। तत्र अहं श्रुतवती विपरीतं भवितुम् अर्हति। स्तोः श्चुना श्चुना स्तोः पाणिनि कुटुम्बे इयम् अन्ना समुत्पन्ना, अतः विपरीतसूत्रमपि कृतवती। इदानीं पाणिनिः एवं कृतवान्, पाणिनि कुटुम्बे सञ्जाता इयम् अन्ना, एवं सूत्रं तथा नास्ति। इदानीम् अहं वदामि, उत्तरं वदामि। इदानीं सूत्रे किमुक्तं? सकारतवर्गयोः शकारचवर्गाभ्यां योगे इति उक्तम्। वदति पद्मावती, ज्ञातं वा पद्मावती? योगे, योगः नाम किं? सम्बन्धः। किं परे भवेत् इति उक्तं वा? नास्ति। एवं चेत् एतत् पूर्वं भवति, तत् परं भवति। एवं च योगः सम्बन्धः वर्तते वा न वा? तत्र साक्षात् सम्बन्धः वर्तते, अत्र विपरीतसम्बन्धः वर्तते, तावदेव। अतः अत्र सूत्रस्य अवकाशः वर्तते। अतः विष्णः इत्यत्र नकारस्य कुतो वा न्यकारः च च ज ज ञ इति ञ इति कुतः न आगच्छति इति प्रश्नः आगतः। अतः उत्तरं किं? शात् इति सूत्रम् आगतम्। शात् इति सूत्रेण सकारतवर्गयोः अतः किमुच्यते? शात् परस्य तवर्गस्य च्युत्वं न स्यात्। शकारात् परे यदि तवर्गः भवति तर्हि च्युत्वं न भवति। प्रश्न वदतु। Анна, я по-русски скажу. В общем, у нас, значит, получается, что во всех остальных случаях, помимо вот этой сутры шат, если у нас в начале будет ша или ча варга, а потом будет са или та варга, то будут сандхи. Да? Да, я так поняла, что она работает в обе стороны. Прикольно. Сакшат и випаритам самбандха. अतः Я что-то не помню таких примеров. А можно какие-то примеры? विपरीतरूपेण वा साक्षात् रूपेण वा सम्बन्धः वर्तते किल। इदानीं पश्यतु, इदानीं मम पुरतः इदानीं साक्षात् इदानीम् अन्ना वर्तते, ज्ञातं वा? किम् अन्नायाः पुरतः अहं नास्मि वा? वर्तते, योगः सम्बन्धः इत्येव। मम अन्नायाः इदानीं सम्बन्धः वर्तते इति अहम् उक्तवान्। किम् अन्नायाः मम संयोगः नास्ति वा? सम्बन्धः नास्ति वा? सम्बन्धः भवति। इदानीं यदि एवं वदामि, मत्पुरतः यः वर्तते सः कथयेत् इति यदि अहं वदामि तर्हि मम कथने तदानीम् अवकाशः न भवति। मम पुरतः यः वर्तते इति यदि वदामि तर्हि मम पुरतः भवन्तः भवत्यः सन्ति, भवताम् एव कथने अवकाशः भवति, पुनः मम अवकाशः न भवति पुरतः इति यदि अहं वदामि। परन्तु मम योगे ये सन्ति, मम सम्बन्धे ये सन्ति, तेषाम् अवकाशः इति यदि अहं वदामि, मत्पार्श्वभागे कश्चित् पुरुषः यदि भवति तस्यापि अवकाशः भवति। योगः नाम सम्बन्धः, तावदेव। अन्य विशेषविचारः नास्ति। अतीव चिन्तनं मास्तु, सुखेन समाप्तिः। अनन्तरम् तद् अतः अत्र किम् उक्तं? रामश्चिनोति, तदपि तदेव उक्तं। रामस् चिनोति, रामश्चिनोति इति रूपं सिद्ध्यति। अत्र
यद्यपि अत्र कश्चन विशेषः वर्तते पश्यतु अन्न सच्चित् इति वर्तते सत् चित् इत्यत्र अस्य सूत्रस्य साक्षात् अवकाशो नास्ति यद्यपि कथं वर्तते सूत्रं सत् चित् इति वर्तते अस्माभिः किं चिन्तितम् अत्र तवर्गः वर्तते तकारः वर्तते चितु इति पुरतः चकारः वर्तते अतः तकारस्य चकारः आगच्छति सच्चित् इति रूपं सिद्ध्यति इति वयं ब्रूमः एवं किल तथा नास्ति अन्न तथा न किं वक्तव्यम् अत्र अत्र श्चुत्वम् आगच्छति अत्र अर्थात् तकारस्य किम् आगच्छति चकारस्य चकारः यद्यपि आगच्छति अनेन सूत्रेण परन्तु झलां झषोन्ते इति सूत्रं वर्तते किल झलां झषोन्ते इति सूत्रस्य एतत् सूत्रम् असिद्धम् अस्ति तत्सूत्रं किं जानाति ओहो अत्र सत् चित् इत्येव वर्तते इति जानाति तत्सूत्रम् अतः झलुवर्णानां जशुवर्णाः भवन्ति अतः किं भवति सत् चित् इति स्थिते तकारस्य दकारः आगच्छति सद् चित् इति भवति सद् चित् इति भवति अनन्तरं किं भवति अनन्तरं श्चुत्वं भवति पुनः सद् चित् इति तदानीं श्चुत्वं सद् चित् दकारः यद्या वर्तते तदानीमपि तवर्गः एव वर्तते किल अतः किं भवति श्चुत्वम् आगच्छति श्चुत्वस्य आगमने किं भवति च च ज इति जकारः आगच्छति इदानीं सज चित् इति भवति सज चित् इति अनन्तरं किम् आगच्छति पुनः खरिच इति अन्यत् सूत्रं वर्तते खरिच इत्यस्मिन् सूत्रे किम् उच्यते चर्त्वम् उच्यते जकारस्य चकारः आगच्छति इति तत्र उक्तम् एवंस्य पुनः जकारस्य खरिच इति सूत्रेण पुनः चकारः आगच्छति इदानीं किम् अभूत् इदानीं चकारे सच्चित् इति रूपं सिद्धम् यद्यपि एवं भवति ज्ञातं वा अस्माभिः पूर्वं मया उक्तं किल आरम्भे सत् चित् चकारः यद्यागच्छति सच्चित् इत्यागच्छति साक्षात् इति परन्तु तथा न आगच्छति एवं क्रमेण वक्तव्यम् हरे नमः अन्ना ज्ञातं वा ज्येष्ठं सर्वदा प्रथमतया वक्तुम् अर्हति ज्येष्ठं तदनन्तरं कः सूत्रकार्यं करोति तदनन्तरं प्रायः चर्त्वमस्ति ज्येष्ठं सर्वदा प्रथमतया अनन्तरं यतः तस्य असिद्धं कस्य झलां झषोन्ते इति सूत्रस्य सत् चितु इत्यत्र स्तोश्चुनाश्चुः इति सूत्रेण अत्र चकारः आगतः इति न ज्ञातं तस्य अतः किं करोति जलां झषोन्ते इति सूत्रेण दकारस्य पुनः किम् आगच्छति सद् इति भवति तकारस्य जश् भवति झल् वर्णानां जश् भवति जश् वर्णाः भवन्ति जभन्य गडदश् जबगडदश् कपचडदो कपै शससर् हल् झल् भवति तस्य जश् भवति जबन्य गडधश् जबगडदश् इति वर्तते जबगडदश् इति वर्तते किल तत्र जश् भवति अतः अनन्तरं वदतु पुनः अहं एकवारं वदामि ज्येष्ठं तत्र
39 and Shtutvam is 8 to 39 and Shtutvam 8 4 40. So never तदेव अस्माकं नियमः वर्तते पूर्वत्र सिद्धं सपादसप्ताध्यायीं प्रति त्रिपादि असिद्धा त्रिपादि नाम किम् आहत्य कति सूत्राणि वर्तन्ते 8 अध्यायेषु सूत्राः वर्तन्ते प्रति अध्यायं कति पादाः सन्ति 4 पादाः भवन्ति एवञ्च 7 अध्यायः तथा एकपादः तत्र यानि सूत्राणि सन्ति तेषां सूत्राणाम् अन्यत् त्रिपादेषु यानि सूत्राणि सन्ति तानि सूत्राणि न ज्ञातानि सपाद सप्ताध्यायीं प्रति त्रिपादि असिद्धा अतः स्तोश्चुनाश्चुः इति सूत्रं 8440 अतः किं भवति 8440 मीन्स् त्रिपादि मध्ये इदं सूत्रम् अन्तर्गतम् एवञ्च झलां झषोन्ते इति सूत्रं वर्तते तत् पुनः सपाद सप्ताध्यायी सूत्रमध्ये वर्तते अतः तस्य एतद् न ज्ञातं स्तोश्चुनाश्चुः इति सूत्रेण आगच्छति इत्येव न ज्ञायते तस्य अतः एवं क्रियते तस्य सूत्रस्य संख्या का झलां झषोन्ते 39 8 to 39 no नैव 8 to 39 अष्टा द्वे नवतिंशत्तमः यस् समीचीनं यतः किमुक्तम् अस्माभिः त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धम् इति उक्तं किल त्रिपादि मध्येपि पूर्वसूत्रस्य परसूत्रे किम् आगच्छति इति न ज्ञायते अतः 8.2 मध्ये यत् सूत्रं वर्तते तस्य सूत्रस्य 8.4 मध्ये यद् वर्तते तत् न ज्ञायते किम् अन्ना जास्त्वं सर्वदा कुर्मः निमित्तमस्ति चेत् सर्वदा कुर्मः तदनन्तरम् अग्रे गच्छामः अग्रे सूत्र अस्ति चेत् अग्रे कार्यं कुर्मः यस् समीचीनम् अनन्तरं ष्टुनाष्टुः इति अन्यत् सूत्रं ष्टुनाष्टुः इति सूत्रस्य अर्थः कः स्तोः इति पूर्वसूत्रात् अनुवृत्तिः भवति स्तोश्चुनाश्चुः इत्यत्र स्तोः इति वर्तते तस्य अनुवृत्तिः अत्र क्रियते अतः स्तोः सकारतवर्गयोः पुनः शकारटवर्गाभ्यां योगे ष्टुना योगे ष्टुना नाम शकारटवर्गाभ्यां योगे ष्टुः स्यात् शकारटवर्गौ स्युः इति अर्थः एवञ्च रामषष्ठः इदानीं ज्ञायते रामः प्लस षष्ठः रामः इत्यत्र विसर्गस्य पुनः विसर्जनीयस्य सः इति सूत्रेण सकारः आगच्छति रामस् षष्ठः इति अभूत् इदानीं सकारस्य केन साकं सम्बन्धः योगः वर्तते षष्ठः इति शकारेण साकम् उत्तरत्र सम्बन्धः वर्तते एवञ्च सकारस्य शकारयोगे पुनः किं भवति शकारः आगच्छति इत्येव उक्तम् अतः रामः रामस् षष्ठः सकारस्य पुनः शकारस्य आगमने रामषष्ठः इति रूपं सिद्ध्यति वदतु भवती वदतु То же самое, как и предыдущий сутра, только здесь другие варги задействованы. Ша вместо зубной ше альвеольная ша и вместо зубной варги т. И ча варги задействована та варга, которая тоже альвеольная варга. То есть тоже взаимозаменяется при соединении с та варга будет ш и та варга. Они когда встречаются,
रामसु टीकते इत्यत्र कथं रामः टीकते रामसु टीकते रामष्टीकते सकारस्य टवर्गायण योगात् सकारस्य पुनः शकारः आगच्छति रामष्टीकते इति रूपं सिद्ध्यति अनन्तरं पेष्टा इति भवति पेष्टा इति कथं पेषु इत्येव भवति तत् पेषु प्लस् ता इति भवति पेषु प्लस् ता इति स्थिते शकारस्य तवर्गयोगः वर्तते ज्ञातं वा एतदुदाहरणं कुतः दत्तं विपरीतसम्बन्धः अत्र वर्तते इति प्रदर्शयितुं ज्ञातं वा इदानीं पूर्वं किम् अभूत् सकारस्य पूर्वम् अस्तित्वम् अनन्तरं तत्परे शकारः आसीत् रामष्टीकते इत्यत्र इदानीं तथा नास्ति योगः भवति किं भवति पेषु इति आरम्भे शकारः वर्तते ता इति अनन्तरं तवर्गः वर्तते अथापि योगः वर्तते वा न वा वर्तते अतः किं भवति तकारस्य शकारेण योगात् तकारस्य टकारः आगच्छति पेष्टा इति भवति ज्ञातं वा किम् अभूत् पेष्टा इति भवति अनन्तरं 9 अत्र स्वारस्यं किमिति ज्ञातं वा आं ज्ञातं किं किं पद्मावती पेष्टाः it is another उदाहरणं अत्र पूर्वं श वर्तते अनन्तरं ता वर्ग वर्तते करेक्ट समीचीनं ता वर्ग ता कार ता सेरेब्रल् ता भवति टवर्गः आगच्छति अतः टवर्गस्य आदि तकारस्य टकारः आगच्छति पेष्टा इति रूपं सिद्ध्यति ज्ञातं वा पुनः किं पश्यति पद्मावती सुलभम् अस्ति किल टीका तद्भवतु तदहं वदामि अन्ना अत्र किं विशेषः पेष्टा अभूत् वा तत्र विपरीतं योगः समीचीनं विपरीतः योगः कुमुदाक्षः किमपि विशेषः ज्ञायते वा अत्र Still try to figure it out. It's very slow. I cannot. ओके हरे नमः अन्ना अत्र किं विशेषो नाम भवद्भिः प्रातःकाले प्रतिदिनं पेस्ट उपयुज्यते किल दन्तस्य दामनार्थं तदेव पेस्ट एतत् ज्ञातं वा पेष्टा इति भवति यदि पश्यतु पेस्ट इत्यस्य चूर्णं पेष्टा नाम चूर्णकारकः अहम् पेस्ट नाम चूर्णमेव अतः टूथ पेस्ट इति इंग्लिश भाषायां पेस्ट इति उपयुज्यते किल तस्य किमपि स्वारस्यं वर्तते संस्कृतशब्दः पेस्ट टूथ पेस्ट पद्मावती ज्ञातं वा न ज्ञातम् इति वदति कुतः न ज्ञायते सम्यक् खादति सम्यक् खादति एवम् एतादृश पात्रं गृहीत्वा तदेव चषकेन न पात्रेणैव पानीं पिबति एवं पेस्ट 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 नाम चूर्णं पेष्टा इत्यस्य चूर्णकारकः अतः टूथ पेस्ट टूथ चूर्णं
इदानीं तत्र किम् उपयुज्यते? कोल्गेट् अस्ति वा तत्र? अस्ति। अस्ति वा? अय्यो हरे नमः। नैव सर्वत्र अस्ति आचार्य। तदेव चिन्तयामि इदानीं। नैव भारतदेशे वर्तते, तत्रापि कोल्गेट् वर्तते वा? अनन्तरं किं वर्तते अन्यत् वदतु? ब्लेण्डमेट्। तद् नास्ति, अत्र नास्ति। तत् टूत् पेस्ट् इति वर्तते किल। एवञ्च पेस्ट् इति शब्दः तेषां कथम् उपलब्धम् इति नैव अहं, यद्यपि अहं तत्र गरुडपुराणस्य पठनानन्तरं चिन्तितवान्, किं शाम्पू इति वर्तते किल, शाम्पू, तस्य शाम्पू करणीयं कथम् इति गरुडपुराणे उच्यते, ज्ञातं वा? इदानीं यत् शाम्पू क्रियते किल, तदपि तत्र यदुच्यते तेनैव क्रमेण इदानीमपि शाम्पू इति वर्तते किल, तस्य सिद्धीकरणम् इदानीमपि तथैव क्रियते। तत्सर्वम् अधीत्य ते तथा आचरन्ति। समीचीनम्। अनन्तरं वदतु। अष्टुनाष्टुः पेष्ट तट्टीका। तट्टीका इत्यत्र कथं? ततुटीका तट्टीका। ज्ञातं वा? तट्टीका इति कथं? अत्र विशेषः वर्तते वक्तव्यं। तट्टीका इत्यस्य किम् अर्थः? तस्य टीका तट्टीका, तस्य टीका तट्टीका, तस्य टीका अत्यन्तं समीचीना वर्तते इति ब्रूमः। टीका नाम व्याख्यानं, व्याख्यानम्। अतः टीका इति, तस्य टीका तट्टीका इति विग्रहवाक्यं। तत् प्लस् टीका इति वर्तते। अनन्तरं किं भवति? अत्र तवर्गस्य टीका इति टवर्गेण साकं योगः वर्तते। अतः पुनः पूर्ववत् वक्तव्यं मया तदेव उच्यते। तदु टीका इति दकारः आगच्छति, दकारस्य ष्टुत्वं यदि आगच्छति तर्हि तड् इति ट ठ ड इति डकारः आगच्छति, तड् टीका इति भवति। अनन्तरं पुनः डकारस्य खरिच इति चूर्त्वेन चर्त्वं करणीयं। तदानीं पुनः किम् आगच्छति? चर्त्वे तट् टीका तट्टीका इति रूपं सिद्ध्यति। शीघ्रं वदतु अन्ना, रष्यन् भाषायां वदतु। Ну, здесь особенность этой главы в том, что они все находятся в последней трипаде, и поэтому каждый раз, когда мы делаем сангхи, нам нужно проходить всю эту цепочку. Самое первое здесь в этой цепочке стоит сначала джаштвам. Джаштву мы всегда постоянно должны делать, если для нее есть нимитам. Джаштва – это озвончение гласной. После нее мы делаем саму, ну, например, стохошчунашчуху или штунашчуху, уже там, где делаем после джаштвы, а потом уже делаем чартву, это оглушение ее. То есть вот такая цепочка, она прослеживается вот в этой главе, что мы вот по такой цепочке следуем. Не всегда, но такое есть. Немножко сложно, потому что он цитирует сутры, которые мы еще не проходили. Ну, ничего, она популярная. Просто озвончение, вот это мы их все знаем, она очень популярная. अभूद्वा? А, चक्रिन् डौकसे इत्यत्र कथं? चक्रिन् डौकसे इति आसीत्, नकारस्य टाटा डा न इति नकारः आगच्छति, अतः चक्रिन्न डौकसे इति रूपं सिद्ध्यति, तावदेव। ष्टुत्वं नाम किं नकारस्य? ष्टुत्वं नाम नकारस्य नकारः, अतः चक्रिन् इत्यत्र तवर्गः वर्तते किल, सकारतवर्गयोः शकार टवर्गाभ्यां योगे शकार टवर्गौ स्तः इति उक्तम्, अतः टवर्गस्य अन्तिमवर्णः नकारः, अत्र टवर्गस्य अन्तिमवर्णः नकारः वर्तते, अतः नकारस्य ट ठ ड ड न इति यद् वर्तते नकारः आगच्छति। चक्रिण्य डौकसे
चक्रिण्डौकसे इति रूपं सिद्ध्यति ज्ञातं वा Ну да, вот здесь, например, не надо ничего дополнительного, потому что «не» меняется на «не». इदानीम् अनन्तरम् उत्तरत्र ब्रूमः चक्रिण्डौकसे अभूत् किल अनन्तरं नपदान्ताट्टोः अनाम् नपदान्ताट्टोः अनाम् इत्यत्र कति पदानि सन्ति न पदान्तात् टोः अनाम् इति चतुष्पदम् इदं सूत्रम् अन्न ज्ञातं वा इदानीम् अस्य अर्थः कः पदान्तात् टवर्गात् परस्य अनामः स्तोः ष्टुः न स्यात् ज्ञातं वा पदान्तात् टवर्गात् परस्य परे स्तोः ष्टुः न स्यात् कीदृशस्य अनामः स्तोः नाम भिन्नस्य स्तोः सकारतवर्गयोः ष्टुः न स्यात् इति अत्र लिख्यते इदानीं कुत्र वर्तते उदाहरणं किं षट् सन्तः इति वर्तते षट् प्लस् सन्तः वदतु अत्र किं भवति इति शीघ्रम् Здесь есть нишедха для предыдущей сутры, что если первое слово, но таких очень мало, естественно, если первое слово заканчивается на «т», вот эту альвеольную, и следующее начинается на любую другую, это, в общем, на любое слово, кроме слова «нама». «Нама» — это исключение, будет, сейчас приведут примеры. Но это тогда вот здесь не шетха, это правило не сработает. По идее, и туда должно сработать, и сюда. Но здесь вот запрет стоит шат сантаха, так и останется, я так понимаю, шат сантаха. अत्र इदानीं षट् इति वर्तते तस्य टस्य सन्तः इत्यत्र सकारः वर्तते किल अतः सकारस्य टवर्गेण साकं योगः सम्बन्धः वर्तते अतः पूर्वसूत्रेण किं भवेत् तत्र ष्टुत्वं वक्तव्यं स्यात् परन्तु ष्टुत्वं न आगच्छति कुतः पदान्तात् टवर्गात् परस्य तोः ष्टुत्वनिषेधः अत्र कृतः अत्र पदान्तात् टोः इति वर्तते षट् इति अत्र पदान्तत्वं वर्तते षट् शब्दस्य अतः षट् सन्तः इत्यस्यापि पदान्तत्वं वर्तते एवञ्च पदान्तात् टवर्गात् कः पदान्तात् टवर्गः षट् इति पदान्तभूत टवर्गः तत्र परस्य तोः सन्तः इत्यत्र सकारः वर्तते तस्य पुनः ष्टुत्वं पुनः न आगच्छति अतः किं भवति षट् सन्तः तथैव तिष्ठति अनन्तरं षट् ते अत्र ईष्टे इति वर्तते वा उत्तरत्र वर्तते पदान्तात् किम् ईष्टे इति वर्तते टोः किं सर्पिष्टमम् अनाम् इति लुप्त इदानीम् अत्र अनाम् इति यद्यपि वर्तते अनाम् इत्यस्य अर्थः कः नाम भिन्नस्य इति अर्थः ज्ञातं वा नाम भिन्नस्य इति यद्यपि अनाम् इत्यत्र षष्ठी विभक्तिः अत्र न दृश्यते तथापि अत्र षष्ठी विभक्तिः लुप्ता वर्तते इति ज्ञातव्यम् अतः अनाम् इति पदं लुप्तषष्टीकं पदम्
अर्थकथनकाले अस्माभिः किम् उच्यते नाम भिन्नस्य इति अर्थः उच्यते तत्र अनाम् इत्येव वर्तते अनामः इति षष्ठीविभक्तिः न उक्तं किल इति चेत् तत्र षष्ठीविभक्तिः लुप्ता वर्तते अतः अनाम् इति पदं लुप्तषष्ठीकं पदम् अतः तस्य अर्थस्य कथनकाले नाम भिन्नस्य इति उक्तम् अतः नाम भिन्नस्य इति कथनात् नाम अवयव भिन्नस्य इति कथनात् षट् सन्तः इत्यत्र न आगच्छति षट् सन्तः इत्येव रूपम् अस्माकं सिद्ध्यति इति उच्यते षट्ते इत्यत्र कथं वदतु पुनः षट् ते समानमेव षकारस्य प्रथमं पदं षकारटवर्गाभ्यां योगे षकारटवर्गस्य विपरीतरूपेण वर्तते तावदेव ते इति परे वर्तते टवर्गः पूर्वं टवर्गः वर्तते षट् इति अतः योगः वर्तते अतः किं भवति षट् ते इति तथैव तिष्ठति ईट्टे इत्यत्र पुनः ईडुते इति भवति अत्र पदान्तातु इति अस्माभिः उक्तं षटुते इत्यत्रापि षट् शब्दस्य पदान्तत्वं वर्तते अतः षटुते इत्यत्रापि निषेधः क्रियते अतः षट्टे इति रूपं न सिद्ध्यति षट्टे इति अबद्धं रूपं न भवति अतः पदान्तादिति कथनीयं भवति ईट्टे इति पदान्तादिति यदि न कथ्यते किं भवति इति चेत् ईड् इति ईडस्तुतौ इति धातुः वर्तते अहं देवम् ईडे अस्य अर्थः कः अहं देवस्य स्तोत्रं करोमि इति अर्थः ईडस्तुतौ इति धातुः एवञ्च ईड् इति पदं तत् पदं न भवति अतः ईड् इत्यत्र डकारः वर्तते यद्यपि परन्तु पदान्तडकारः न तत् केवलं धातोः रूपम् एव ईड् इति वर्तते अतः ईड् प्लस् ते इति स्थिते इदानीम् अनेन सूत्रेण अत्र निषेधं कर्तुं न शक्यते अतः किं भवति ईड् ते इति वर्तते चेत् ईट् ते इत्यपि भवति ईट् तकारस्य पुनः टकारः आगच्छति ईट्टे इति रूपं सिद्ध्यति अत्र निषेधः न आगच्छति रष्यन् भाषायां वदति Это нишедха правильно только в конце слова, если, например, как вот здесь приведено шат йогаха сантаха или шат йогаха те, то есть это два разных слова, и висарга на конце слова, тогда нишедха сработает. Если же это прибавление морфем разных частей слова, например, как в слове ит йогаха те, это глагол восхвалять, по-моему, и тогда здесь это нишедха не сработает, сработает правило, что таварга плюс таварга будет таварга, оно сменится. ईट्टे इत्यस्य अर्थः कः अहं देवं सः ईट्टे स्तोत्रं करोति इत्यर्थः ज्ञातं वा ईट्टे देवदत्तः श्रीकृष्णम् ईट्टे अस्य अर्थः कः देवदत्तः श्रीकृष्णस्य स्तोत्रं करोति इति अर्थः ईट्टे अनन्तरं वदतु किं टोः किं पदान्तात् टोः अनाम् इति उक्तम् अत्र टोः इत्यस्य किमर्थः पदान्तात् टवर्गात् इति कुतः वक्तव्यम् टवर्गात् परे इति अत्र उक्तं यद्यपि योगे इति वक्तव्यं स्यात् टवर्गात् परस्य
नामभिन्नस्य सकारतवर्गयोः इति अत्र स्फुटतया उक्तं। पूर्वं यथा उक्तं योगः यदि भवति पूर्वे यदि वा भवेत् अथवा परे वा भवेत् पूर्वे वा भवेत् इति योगः इति पूर्वम् उक्तम्। इदानीं तथा नास्ति। किमुक्तम् इदानीं? टोः टवर्गात् परस्य इति स्पष्टतया अत्र लिखितं वर्तते। एवञ्च पूर्वं यदि भवति तर्हि इदानीं सर्पिषु तमम् इति वर्तते। सर्पिष् तमम्, सर्पिषु तमम् इति इत्यत्र पुनः तमम् इति तवर्गः परे वर्तते। यदि टवर्गात् परस्य इति अत्र उक्तम्, एवञ्च टवर्गात् परे किं वर्तते? तमम् इति वर्तते। यदि न उच्यते तर्हि किं भवति? इदं सूत्रम् यदि न भवति तर्हि किं भवति? तस्य रूपं सिद्ध्यति। अतः सर्पिष्टमम् इति। ज्ञातं वा? यदि तथा टोः टोः इति न उच्यते, केवलं पूर्वं यथा आसीत् तथैव उच्यते। योगः यदि भवति इत्यर्थः सिद्ध्यति। टवर्गात् परे एव सकार तवर्गः भवेत् इति अर्थः न ज्ञायते। तदानीं किं भवति? पदान्ताभ्यां शकारटवर्गाभ्यां परस्य स्तोः ष्टुः न इति यदि अर्थः भवति तर्हि सर्पिषः शकारस्य पदान्तत्वात् ततः परस्य तमपः तकारस्य किं भवति? ष्टुत्वं न स्यात्। यदि ष्टुत्वं न भवति तर्हि सर्पिष्टमम् इति रूपं न सिद्ध्यति। अतः अत्र टोः इति उक्तम्। सर्पिष्टमम् इति रूपम् अस्माकं भवेत्। अत्र यदि टोः इति यदि न उच्यते तर्हि किं भवति? सर्पिष्टमम् इति रूपं न सिद्ध्यति। यतः तत्रापि निषेधः भवति किल। अतः भवती एव वदतु पुनः एकवारं। किम् आसीत् किम् आगच्छति? टोः इति न उच्यते इदानीं। तर्हि किं भवति सूत्रस्य अर्थः? तत्र स्तोः ष्टुना समीचीनं। ष्टुः इति यथा वर्तते तथैव भवति। स्तोः शकारतवर्गयोः शकारटवर्गाभ्यां योगे शकारटवर्गौ स्तः इति भवति। तदानीं किं? सकारतवर्गयोः शकारटवर्गाभ्यां योगे शकारटवर्गौ भवेत्। अतः ष्टुः स्यात् इति उच्यते। एवञ्च किं भवति? तदानीं सर्पिषु तमम् इति वर्तते। सर्पिष्टमम् इति रूपं सिद्ध्यति। इति रूपं सिद्ध्यति। इदानीं यदि टोः इति न दीयते चेत् टवर्गात् परे परे इति यदि उच्यते किं भवति? तदानीं टोः इति कथ्यते चेत् किं भवति? तदानीं न आगच्छति। सर्पिषु इति टवर्गः वर्तते किल, शकारटवर्गयोः इति। तत् टोः टवर्गात् परस्य नाम भिन्नस्य स्तोः इति सर्पिषु तमम् इति भवति। परन्तु मम प्रश्नः अस्ति, सर्पिष्टमं तत्र तमम् इस् प्रत्ययः तत्र पदान्ते न तत्र पदान्तत्वं सर्वत्र भवति भोः। तमप् इति प्रत्ययः, तरप् प्रत्ययः, तमप् प्रत्ययः। गुरुतमः, गुरुः इत्यपि पदान्तत्वं, गुरुः इत्यस्यापि पदान्तत्वं वर्तते। गुरुतमः
अत्यन्तं गुरुः गुरुतमः ज्ञातं वा विग्रहवाक्यं कथम् अत्यन्तं गुरुः गुरुतमः तदा भवति गुरुतरः इति गुरुतमः अनयोः एकः अन्यतरः बहुषु एकः अन्यतमः अन्यतरः अन्यतमः बहुषु एकः अन्यतमः द्वयोः एकः अन्यतरः इति विग्रहवाक्यं तत्र तरपु तमपु इति प्रत्ययः आगच्छति Я не поняла, Анна, объясните, пожалуйста, почему здесь, ну, зачем это говорится, если это уже есть в сутре штуна штуху? Да, и в общем здесь обратная йога не произойдет, если у нас та, буква та альвеольная на конце, и после нее стоит с или т, с или таварга. Вот этой обратной йоги здесь, я так поняла, нет. नज्ञातं चेत् वदतु अन्ना पुनः एकवारं वदामि वक्तव्यं वा इदानीं ष्टोः इति यदि न वदामि तर्हि किं भवति सूत्रस्य अर्थः इति ज्ञातं वा शकार टवर्गयोः सकार तवर्गाभ्यां योगे ष्टुः न भवति इति सूत्रस्य अर्थं भवति इदानीं सर्पिषु तमम् इत्यत्र सर्पिष् इत्यत्र शकारः वर्तते तस्य तमम् इत्यत्र तवर्गस्य योगः वर्तते हरये नमः किं वक्तव्यं पद्मावती ज्ञातं वा परन्तु तत् सूत्रं कार्यं करोति किमर्थं न तद्वदामि आक्षि इति कथनानन्तरं किं वक्तव्यं हरये नमः इति वक्तव्यं ज्ञातं वा कुतः नैव न मया उच्यते भोः भागवते उक्तं श्लोकं लिखतु शीघ्रम् अन्यथा विस्मृतिर्भवति अस्तु पतितः स्खलितो वार्तः पतितः स्खलितो वार्तः शुत्वा वा आदरेण ब्रुवन् आदरेण कुर्वन् आदरेण ब्रुवन् ब्रुवन् हरये नमः इत्युच्चैः मुच्यते सर्वकिल्बिषात् अत्र पतितः नाम इदानीं किं भवति कदाचित् गमनसन्दर्भे एवं पतनं भवति स्खलनं भवति पतितस्खलितः वा आर्तः आर्तत्वं भवति कदाचित् दीनता भवति पतितस्खलितो वार्तः क्षुत्वा क्षुत्वा इत्यस्य क्षुतं कृत्वा क्षुत्वा नाम आक्षि इति क्रियते किल तस्य क्षुवनम् इति संस्कृतभाषायाम् उच्यते क्षुत्वा वा तदानीम् आदरेण ब्रुवन् भक्तिपूर्वकं तदानीं वक्तव्यं किं वक्तव्यं हरये नमः इति उच्चैः वदन् मुच्यते सर्वकिल्बिषात् किल्बिषं नाम पापं सर्वपापात् सः मुच्यते अतः यदा आर्तता भवति दुःखं भवति मनसि अथवा पीडा भवति अथवा अज्ञानं भवति तदानीमपि अस्माभिः हरये नमः इति उच्चैः वदन् न केवलम् अस्माकं मनसि एव हरये नमः इति न वक्तव्यम् उच्चैः हरये नमः इति उच्चैः वदन् मुच्यते सर्वकिल्बिषात् अतः ज्ञानिभिः सर्वदा हरये नमः इति वारं वारम् उच्यते अतः ध्रुवः प्रह्लादः तदा यदा तस्य मनसि भावना भवति तर्हि उच्चैः हरे नमः इति कथयन् आसीत्
इति सप्तमस्कन्धे भागवते उच्यते। अतः क्षुत्वा वा आक्षी इति भवति चेत् तदानीम् अशुद्धिः भवति देहस्य। अतः तस्य तदानीं शीघ्रं पुरुषैः अस्माभिः किं क्रियते, श्रवणयोः स्पर्शः क्रियते। एवं यद्यपि आचमनं करणीयं, केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा इति, परन्तु किमपि आगतं, श्रूयते वा? आम्, श्रूयते। आचमनं कर्तुं न शक्यते इदानीम्। अतः किं करोमि, श्रवणयोः स्पर्शनं करोमि। यतः श्रवणे ब्राह्मणस्य दक्षिणश्रवणे गङ्गादितीर्थानां सान्निध्यं वर्तते। अतः श्रवणस्य स्पर्शनेन गङ्गास्पर्शः अस्माकं भवति। अतः शुद्धिः जायते। अतः हरे नमः इति उच्यते। शुद्ध्यनन्तरं हरे नमः इति कथनेन क्षुत्करणेन यत् पापम् आगतं तत् पापं नष्टं भवति। ज्ञातं वा? एतत् एतावत् सूक्ष्मं वर्तते धर्मः नाम। यतः पापं कुतः आगच्छति? यदि क्षुत्वं क्रियते तर्हि पापं कुतः आगच्छति अन्न? वदतु। कुतः आगच्छति नाम, इदानीं यद्यपि इदानीं पद्मावती कुत्र अस्ति? मम पुरतः वर्तते इदानीं, परन्तु पद्मावती कुत्र अस्ति? तत्र मम लैपटॉप मध्ये दृश्यते, साक्षात् मत्पुरतः नास्ति। यदि साक्षात् पुरतः भवति तर्हि एतत् क्षुवनम् इति यद्वर्तते तत् समयं तत् आपृच्य पृष्ट्वा न आगच्छति, झटिति आगच्छति। अन्यत् यदि गन्धः भवति, सुगन्धो वा दुर्गन्धो वा, तदानीं आक्षी इति तदानीम् अज्ञानपूर्वकं झटिति आगच्छति। तर्हि पुरतः यः भवति किल, तस्य पुरुषस्य अनायासेन स्नानं भवति, तेन अस्माकं पापं भवति। तस्य अशुद्धिः अस्माभिः कृता वर्तते, अतः अस्माकं पापं भवति। तस्य पापस्य अपनोदनार्थं किं क्रियते? अत्र स्पर्शनं कृत्वा हरे नमः इति उच्यते। हरे नमः, समीचीनम् अभूत्। सर्पिष्टमम् अभूत्। अनाम्नवति नगरीणाम् इति वाच्यं, न केवलम् अनाम् इति वक्तव्यं, षण्णाम् इति वर्तते। इदानीम् उदाहरणं दीयते। षट् प्लस् नाम् इति वर्तते। षट् प्लस् नाम् इति यदि भवति, नाम भिन्नस्य इति उक्तम्। यदि न उच्यते तर्हि षट् प्लस् नाम् इत्यत्र तत्रापि ष्टुत्वं न भवति। ष्टुत्वं न भवति चेत् का हानिः? षण्णाम् इति रूपं न सिद्ध्यति, तत्र ष्टुत्व निषेधः आगच्छति। अतः किम् उक्तं? नाम भिन्नस्य इति उक्तं। नामपदे नकारः वर्तते, स तु नकारः तवर्गमध्ये पतितः। एवञ्च षटु इत्यत्र टवर्गस्य तवर्गेण साकं योगः वर्तते नाम इत्यत्र। एवञ्च तत्रापि ष्टुत्व निषेधः यदि आगच्छति तर्हि षण्णाम् इति रूपं न सिद्ध्यति। अतः नाम भिन्नस्य इति अस्माभिः उक्तम्। एवञ्च नकारः यद्यपि तवर्गः वर्तते षट् प्लस् नाम् इत्यत्र, परन्तु नाम् इति नाम शब्दः वर्तते, नाम भिन्नस्य निषेधः कृतः। अतः अत्र ष्टुत्वम् आगच्छत्येव। षट् प्लस् नाम् इत्यस्य नकारस्य सावर्ण्येन ट ट ड ड न इति नकारः आगच्छति, षण्णाम् इति रूपं सिद्ध्यति। समीचीनं वा? अनन्तरम् एवमेव एवं चेत् षट् प्लस् नवतिः इति वर्तते। तत्र किं कुर्मः? नाम भिन्नपदं वर्तते नवतिः इति। अत्र नकारस्य नत्वम् अस्माकम् आवश्यकं। षण्णवतिः इति भवेत्।
यदि न उच्यते तर्हि अनेन सूत्रेण तत्रापि ष्टुत्वस्य निषेधो भवति। एवञ्च षण्णवतिः इति रूपं न सिद्ध्यति, अतः तत्र वार्तिकम् आगतं। न केवलं नामभिन्नस्य इति चिन्तनीयं, नाम षण्ण अनाम नवति नगरीणाम् इति वाच्यम्। अतः नवति नगरी इत्यादि शब्देषु नकारः वर्तते, नकारः तवर्गे अन्तर्भूतः, एवञ्च शकारस्य तवर्गेण साकं योगः वर्तते। ष्टुत्वम् अस्माकम् आवश्यकं। यदि अनाम् इत्यस्य अनाम् इत्यत्र केवलं नामपदस्य भिन्नम् इति नार्थः, नाम नवति नगरी इति तेषां पदानां संयोजनेन अत्र ष्टुत्वम् आगच्छत्येव। षण्णवतिः षण्णगरी इति रूपं सिद्ध्यति, अन्यथा एतद्रूपं न सिद्ध्यति अस्माकम्। अन्य ज्ञातं किल? समीचीनं, सुलभं वर्तते। Здесь просто такая цепочка получается, я поняла, я сейчас почитала. Получается, с того, что на штуху после с и таварги смена на ш и таваргу. Но если слово заканчивается на т и после нее идет таварга, если это вот как дату плюс суффикс, тогда санхи произойдет. Но если в конце слова, тогда санхи не произойдет. Почему там сказано именно после та? Потому что если было бы сказано для всей сутры, например, с са и ша, то это было бы неправильно. Например, вот это сарпиш плюс тамам, тогда бы санхи не произошло, осталось бы сарпиш и зубная тамам. Но оно изменилось. И также не произошли бы вот эти вот, которые в конце вартика стоит, шаннаватихи, шаннагарьям, вот эти вот санхи. То есть здесь обратной йоги нету, только если падантат таха. Вот тогда обратной йоги нету. Шат сантаха не будет санхи. А какая для обратная йога? Я что-то вообще ничего не понимаю. Стохо, штуна или штуна стохо. Может работать в одну сторону и может работать в другую сторону, эта сутра. Но если в ту сторону всегда работает, после с, после т варги, после ш, если это все прибавится, оно сработает. В обратную сторону, если та варга плюс та варга сработает только если морфемы вот эти две соединились, как в слове ит-те. А если же это на конце слов, то она не сработает в обратную сторону, этот нюанс. अभूत् वा? अत्र अयं विशेषः वर्तते, पश्यतु अण्णा। षण्णवतिः इति वर्तते, यद्यपि रूपं कथं भवति, षड् प्लस् नवतिः। ओके, षट् प्लस् नवतिः टकारस्य डकारः आगच्छति, केन सूत्रेण भवति? पुनः जष्टुम् इति आगच्छति, षड् नवतिः इति भवति, षड् नगर्यः इति भवति। अत्र नकारस्य ष्टुत्वे किम् आगच्छति? षड् नवतिः इति भवति। किं भवति? कस्य इदानीं ष्टुत्वम् आगच्छति? नकारस्य नकारः आगच्छति। एवञ्च षड् नवतिः इति भवति। नवतिः इति आसीत्, नवतिः इति टाटा डाडा न आगच्छति, षड् नवतिः इति भवति। षण्णवतिः इति कथम्? अतः षड् नगर्यः इति भवति। अतः यरोनुनासिके अनुनासिको वा इति सूत्रं वर्तते। यरः अनुनासिके परे अनुनासिको वा स्यात् इति सूत्रम्। अत्र षड् नवतिः इति इत्यत्र ट न इति यद् वर्तते तस्य अनुनासिकसंज्ञा वर्तते। अतः षड् इत्यत्र विद्यमानस्य डकारस्य अनुनासिकत्वम् आगच्छति। यर्वर्णः डकारः, अतः तस्य परे अनुनासिके परे
अनुनासिकवर्णः कः? नकारः, नगर्यः इति। तत्परे डकारस्यापि नकारः विकल्पेन आगच्छति, षण्णवतिः इति रूपं सिद्ध्यति, अथवा षड्नवतिः इति अपरं रूपं सिद्ध्यति। यतः यरो अनुनासिके अनुनासिको वा इति विकल्पेन अनुनासिकसंज्ञा उक्ता, अतः अनुनासिकः आगच्छति इति उक्तम्, अतः विकल्पेन। अतः षड्नवतिः इति एकं रूपं, षण्णवतिः इति अनुनासिक आगमने षण्णवतिः षण्नगर्यः इति रूपं सिद्ध्यति। ज्ञातं वा? षड्नवतिः इत्यपि रूपं वर्तते विकल्पेन अनुनासिकत्वं। यरो अनुनासिके अनुनासिको वा इति सूत्रम्। इदानीं पश्यतु, तत् प्लस् मानम् इति भवति। वदतु, तत् प्लस् मानम्। इदानीं किं भवति? तन्मानम् इति उच्यते अस्माभिः। कथम् एतत् सिद्ध्यति? तत्र मा इति वर्तते किल, न्यमगणनं नासिका च इति उक्तम्। अतः अनुनासिकत्वं कस्य वर्तते? तत् मानम् इत्यत्र मकारस्य अनुनासिकत्वं वर्तते। ततु इत्यत्र तकारस्य पुनः यर् वर्णेषु तकारः अन्तर्भूतः। एवञ्च यरः अनुनासिके परे अनुनासिकः वा स्यात्, विकल्पेन भवति। एवञ्च ततु इत्यत्र तकारस्य अनुनासिकत्व आगमनं नाम किं? त त द ध न इति नकारः आगच्छति, अतः तन्मानम् इति भवति। षड्नवतिः इत्यत्र किं भवति? षडु इति पुनः टवर्गः एव वर्तते। षडु इत्यत्रापि नवतिः इत्यत्रापि टवर्गः एव वर्तते। अतः टवर्गस्य अनुनासिकत्वं नाम किं? ट ट ड ड न इत्येव। अतः षण्णवतिः षण्नगर्यः इति रूपं। ततु मानम् इत्यत्र तण्मानम् इति न भवति। तकारस्य अनुनासिकत्वं नाम तद्वर्गे यः अनुनासिकः वर्तते सः आगच्छति। तवर्गे अनुनासिकः कः? त थ द द न इति नकारः, अतः ततुमानं तन्मानं। ज्ञातं वा? चितु मयः चिन्मयः इति रूपं सिद्ध्यति, तद्वदेव। रष्यन् भाषायां वदतु, अनन्तरम् अहं गच्छामि। बहु समयः अतीतः, अन्यः पाठः आगच्छति। हरये नमः इति वदतु। हरये नमः। हरये नमः। हरये नमः। Анна, я все равно не понимаю, где тут говорится, что в обратную сторону она может превратиться. Я смотрю на сутры и не вижу этого. Сейчас, можно я поделюсь экраном, потому что я все это записывала. Сейчас. Вот. Вот это Шчутва. Вот ее основная. Вот смотрите, есть вот эта вот книжечка маленькая Сандхи. Да, есть же она у вас? Сандхи такая, Санскрита Бхарати книжечка маленькая. Если она у меня есть, мы вышли в группу. И я по ней делала конспект и по учительнице. В общем, вот она, вот эта главная сутра Стохош Чунаш Чуху. Основные три случая, когда это сандхи произойдет: С плюс Шей Чаварга, Таварга плюс Шей Чаварга, Чаварга плюс Таварга. Соответственно, вот эти все запреты, смотрите, она получается Таварга плюс Чаварга вот здесь Чаварга плюс Таварга, то есть это взаимозаменяемое, да, туда йога и сюда йога. Плюс вот здесь С и Шей и Чаварга. Здесь как бы, ну вот такая еще дополнительная. То есть вот на вот этих двух последних вот мы видим, что йога произошла и туда, и сюда, то есть правило сработало в обе стороны. Единственное, что запретная сутра стоит вот только шат, но это вообще редко, и это в середине слова. То есть, ну вот здесь понятно, да? Примеры на них вы спрашивали еще. Вот здесь, например, вот смотрите, у меня здесь на каждое правило пример есть. Манас чанчалам, манаш чанчалам. Таварга плюс чаварга, сат чит, сат чит.
И Бхагават Шактихи, Бхагават Шактихи. Там еще будут дополнительные, по-моему, сандхи вот к этой. Вот. Я здесь цветом выделяла, получается, где какая буква, куда последует. Потом ча варга плюс та варга. Вот ядж, йогаха, наха, ягняха. Вот она ядж. Где она здесь? Ча-ча-джа. Ядж. И присоединилась на. Вот это на присоединилась. Соответственно, дже сменилась на ня. Вернее, ядж плюс наха стала яджняха. Вот не сменилась на вот эту, на вот это dental сменилась на вот это вот яджняха. То же самое со словом раджна произошло, раджня. Возможно, раздельных слов таких везде мы не найдем примеры, да? Вот на вот эти вот. Вот. И вот так. Но это вот прошлая сутра, про которую мы говорили. Я не знаю, понятно здесь. Кумадакша Махадая Бхаванапи Пашьятива. Basically, only these three rules, if we memorize now, so after Visarga will be substituted with Sakara, and if the next word starts with Sha or Cha, will be Sha, like Ramaha Shete, Ramas Shete, Ramash Shete. Few sutras will be there, few rules. Tavarga plus She or Chavarga, it is here. Sat plus Chit, Sat Chit, Bhagavat Shaktihi, Bhagavat Shaktihi. And next, Chavarga plus Tavarga will be Chavarga. Is Kutra Chavarga here in the middle of the word. Yaj Yogaha Naha. Dental na will be substituted with Chavarga nya. Будет yagnya. Or so this is Shchutva Sandehi. And here we see, здесь мы видим и туда работает неплохо, за исключением вот только вот этой шат, что ша плюс таварга не сработает. Шат парасья таварга чутвам на сьят. Только после буквы ш этой йоги не произойдет. А вот здесь, в этой сутре, здесь больше не шедхи, поэтому вообще здесь много запретительных, поэтому вообще лучше не говорить, что произойдет обе йоги. Туда, что, как, поняли, да? В общем, надо, вот смотрите, в той книжечке я вот эти 4 правила нашла. Стохо, штуна, штуху. Все, после се плюс ше и таварга, после таварги плюс таварга. Потом обратная йога произойдет ш плюс таварга. И вот эта йога, она все-таки происходит, но вот здесь вот не шедхи начинается на 4-м месте. Вот если давайте тоже по примерам. Итак, стохо, штуна, се и таварга will be changed with ш и таварга, альвеольные, если они встречаются вместе. Давайте просто примеры посмотрим. Вот с, когда встречается с ш и т. Балас шаштаха, балаш шаштаха. Рамаха тикате, рамас тикате, рамаш тикате. Это са, висарга зачастую это будет, встречается с ш и таваргой. Теперь обратно. Таварга встречается с таваргой. Их тоже очень мало. Они в основном у нас, мы их встречаем в этих, в серединке. Тад дамаруху. Вот она тад, 3-я буковка д. И дамаруху, вот она отсюда начинается. Д просто сменится на вот эту д. Почему? Потому что таварга сестане, таварга агачати. Вот здесь таварга плюс таварга будет таварга. Таддамаруху произойдет. Потом у нас следующее, если на ше заканчивается и
таварга прибавляется, опять таварга встанет. Например, иштам, да, иштаха. И, ну и там другие, вот таких много слов, да, когда мы видим в середине слова «шт». Я сейчас уже даже их все не вспомню. Вот таких мы часто встречаем вот в это. Иштаха. Прештахау. Или какое тут было еще слово? Пиштапачанена. Что-то такое у нас было. Вот. И вот теперь четвертое, вот здесь это нишедха. По идее, обратной связи таварга плюс таварга иногда произойдет, иногда нет. Если это середина слова, как дхату плюс окончание т, то произойдет сандхи. Ид, йогахате будет итте, потому что это дхату, а это окончание. Если же это в конце слова или в конце пратипадикам, то этого не произойдет, как, например, где тут было? Вот, шаш сантаха, да, вот который у нас стоит. Это конец слова, и здесь будет шат сантаха, дальше не произойдет. Шат шантаха не произойдет. Вот, видите, шад шантаха неправильная форма. Это только если та стоит в конце пратипадикам или в конце слова. Если она стоит в конце дхату перед окончанием, то будет сандхи. Теперь, почему Ачарья спрашивал, почему мы говорим, что в нишедхе тохо обозначено? Потому что только для тохо. Сутра-то у нас работает не только для таварги, но еще для се, для ше. И нам вот их туда не надо, в эту нишедху. Потому что у нас есть следующие вот эти вот. Шаннамаха, Шаннаватихи, Шаннагарья. Или вот которые вот это слово сарпиш тамам. Если бы мы вот здесь то не сказали, а применили эту нишедху для всего случая, то сарпиш плюс тамам так бы осталась зубная тамам, а надо, чтобы она сменилась Почему на осталось? Она альвеолу. бы не осталась, тут же сказано падантат. Вот, я у него спросила падантат, а это и есть падантат, потому что пратипадикам это уже сам по себе считается паданта. Сарпиш это уже падам. Очень интересно. Сарпиш плюс тамам это уже падантат. И вот здесь, например, шаш тамам, они же, получается, если это пратея, то пратея, она прибавляется к падам, получается. Я так поняла. А вот здесь дхату, видите, ит, йогахате, это дхату, это как бы не падам, получается. Возможно, я ошибаюсь, но это вот сколько моих знаний хватает. Вот. И теперь вот эти три случая, смотрите, Вартика говорит нам про три случая, где происходит вот это просто не становится анунасика. Шат стала шад, а потом стала шан. Перед словами нама, наватихи, нагари, например, шан нама, шан наватихи, шан нагари, произошло вот такое. Сначала шат, потом джаштва произошла шад, потом анунасика произошла. Мы их еще не изучали, он вперед пошел. Здесь 3 сутры произошли, но они так идут и в учебнике, кстати говоря, поэтому вот так. Теперь он еще сказал про такую вещь, как, смотрите, джаштвам всегда произойдет, практически всегда с нее мы начинаем. Джаштвам – это озвончение согласной в конце слова и перед любыми гласными и звонкими согласными. То есть, когда мы делаем объяснение, все в ют-подтихи, посмотрите, вот здесь преподавательница показывала это в ют-подтихи, вот здесь, например. Вот это называется в ют-подтихи, да? Вот у нас есть слова шан плюс нама. Сначала шакара сменилась на дакару по правилу джаштвам. После этого произошло штутвам, по правилу штутвам на сменилась на в слове нама. И потом д еще сменилась на не по правилу анунасика. И вот всегда вот здесь всегда будут несколько сутр. Вот мы сейчас зашли вот в эти 3 пади, и там всегда будут несколько сутр работать.
И их очередность важно очень знать тоже. Но очередность такова, что сначала всегда идет джаштвам, даже когда, только если перед глухой, тогда нету джаштвам, а так она всегда, мы ее должны произнести, потому что она может, иногда может быть так, что она произойдет, а потом обратно в чартве на себя поменяется на глухую. Но мы ее должны произнести. Не знаю, ну вот, короче, на мой взгляд, вот если я найду, я вышлю эту санхи, но, по-моему, ее нету. Софт-копи нету у меня этой книги. Короче, я вот эти вот себе выделяла, я тоже сейчас все это запомнить не могу, вот эти вот штучки. Если что, картиночки, вы сфотографируй, вышли. Спасибо. Я пока что большинство сижу и смотрю по Харинамамритам Якорне. Она мне вот просто кристально понятна, а тут я вообще вот только сравнивая с тем, как это Джива Госвами объясняет, я могу что-то тут понять. Ну, честно говоря, они на интуиции, они все срабатывают, мы их все видим с вами. Это чисто вот эти вот сейчас столько правил, просто правила, ну это как в учебнике, как в русский язык мы в школе учили, нас там заставляли правила запоминать. Оно-то по интуиции, мы все равно их знаем. Просто кому нужны именно правила. Для грамматических зануд. Да. В общем, вот все, да? Кумудакша Махаде, Атра Апи Тадева. You will just see them in Bhagavad Gita. I think that if you can see these examples, Balas Shashtaha, Ramas Shashtaha, Ramas Shashtaha, Taddamaru, Taddamaruhu. Tan or Taddamaru? Taddamaruhu. So it will be interchanged. Ta will come to ta, increasing a little bit into one step. And se will be substituted with sha. If in the previous rule it was che and she, here is more like te and she, so same. Ishtaha, this rule. So I don't know what to say more. You have questions? Ну, не знаю, что еще сказать. Рае намаха. Рае намаха.